श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 29 सर्गः। समीक्ष्य विमलं व्योम गतविद्युद्बलाहकम् सारसाकुलसङ्घुष्टम् रम्यज्योत्स्नानुलेपनम् समृद्धार्थं च सुग्रीवम् मन्दधर्मार्थसङ्ग्रहम् अत्यर्थं चासतां मार्गम् एकान्तगतमानसम् निवृत्तकार्यं सिद्धार्थं प्रमदाभिरतं सदा प्राप्तवन्तमभिप्रेतान् सर्वानेव मनोरथान् स्वां च पत्नीमभिप्रेतां तारां चापि समीप्सिताम् विहरन्तमहोरात्रं कृतार्थं विगतज्वरम् क्रीडन्तमिव देवेशं गन्धर्वाप्सरसां गणैः मन्त्रिशून्यस्तकार्यं च मन्त्रिणामनवेक्षकम् उच्छिन्नराज्यसन्देहम् कामवृत्तमिव स्थितम् निश्चितार्थोऽर्थतत्त्वज्ञः कालधर्मविशेषवित् प्रसाद्य वाक्यैर्विविधैः हेतुमद्भिः मनोरमैः वाक्यविद्वाक्यतत्त्वज्ञम् हरीशं मारुतात्मजः हितं तथ्यं च पथ्यं च सामधर्मार्थनीतिमत् प्रणयप्रीतिसंयुक्तं विश्वासकृतनिश्चयम् हरीश्वरमुपागम्य हनुमान् वाक्यमब्रवीत्। राज्यं प्राप्तं यशश्चैव कौलीश्रीरभिवर्धिता मित्राणां संग्रहः शेषः तद्भवान् कर्तुमर्हति। यो हि मित्रेषु कालज्ञः सततं साधु वर्तते तस्य राज्यं च कीर्तिश्च प्रतापश्चापि वर्धते। यस्य कोशश्च दण्डश्च मित्राण्यात्मा च भूमिपा समान्येतानि सर्वाणि स राज्यं महदश्नुते। तद्भवान् वृत्तसम्पन्नः स्थितः पथि निरत्यये मित्रार्थमभिनीतार्थं यथावत् कर्तुमर्हति। सन्त्यज्य सर्वकार्याणि मित्रार्थे यो न वर्तते सम्भ्रमाद्धिकृतोत्साहः सोऽनर्थेनावरुध्यते। यो हि कालौ व्यतीतेषु मित्रकार्येषु वर्तते स कृत्वा महतोऽप्यर्थान् न मित्रार्थेन युज्यते। तदिदं मित्रकार्यं नः कालातीतमरिन्दमा क्रियतां राघवस्यैतत्
वैदेह्याः परिमार्गणम् तदिदं वीर कार्यन्ते कालातीतमरिन्दमा न च कालमतीतं ते निवेदयति कालवित् त्वरमाणोऽपि स प्राज्ञः तव राजन्वशानुगः कुलस्य हेतुः स्फीतस्य दीर्घबन्धुश्च राघवः अप्रमेयप्रभावश्च स्वयं चाप्रतिमो गुणैः तस्य त्वं कुरु वै कार्यं पूर्वं तेन कृतं तव हरीश्वर कपिश्रेष्ठान् आज्ञापयितुमर्हसि न हि तावद्भवेत् कालः व्यतीतश्चोदनादृते चोदितस्य हि कार्यस्य भवेत् कालव्यतिक्रमः अकर्तुरपि कार्यस्य भवान् कर्ता हरीश्वर किं पुनः प्रतिकर्तुस्ते राज्येन च वधेन च शक्तिमानतिविक्रान्तः वानरर्क्षगणेश्वर कर्तुं दाशरथेः प्रीतिम् आज्ञायां किं नु सज्जसे कामं खलु शरैः शक्तः सुरासुरमहोरगान् वसे दाशरथिः कर्तुं त्वत्प्रतिज्ञामवेक्षते प्राणत्यागाविशङ्केन कृतं तेन महत्प्रियम् तस्य मार्गामवैदेहीं पृथिव्यामपि चाम्बरे देवदानवगन्धर्वाः असुराः समरुद्गणाः न च यक्षा भयं तस्य कुर्युः किमिव राक्षसाः तदेवं शक्तियुक्तस्य पूर्वं प्रियकृतस्तव रामस्यार्हसि पिङ्गेश कर्तुं सर्वात्मना प्रियम् नाधस्तादवनौ नाप्सु गतिर्नोपरि चाम्बरे कस्यचित् सज्जतेऽस्माकं कपीश्वर तवाज्ञया तदाज्ञापय कः किं ते कुतो वापि व्यवस्यतु हरयो ह्यप्रधृष्यास्ते सन्ति कोट्यग्रतो नघा तस्य तद्वचनं श्रुत्वा काले साधु निरूपितं सुग्रीवः सत्त्वसम्पन्नः चकारमतिमुत्तमाम् सन्दिदेशातिमतिमान् नीलं नित्यकृतोद्यमम् दिक्षु सर्वासु सर्वेषां सैन्यानामुपसङ्ग्रहे यथा सेना समग्रामे यूथपालाश्च सर्वशः समागच्छन्त्यसङ्गेन सेनाग्राणि तथा कुरु ये त्वन्तपालाः प्लवगाः शीघ्रगा व्यवसायिनः समानयन्तु ते शीघ्रं
त्वरिताः शासनान् मम स्वयं चानन्तरं कार्यं भवानेवानुपश्यतु त्रिपञ्चरात्रादूर्ध्वं यः प्राप्नुयादिह वानरः तस्य प्राणान्तिको दण्डः नात्र कार्या विचारणा हरींश्च वृद्धानुपयातु साङ्गदः भवान् ममाज्ञामधिकृत्य निश्चितम् इति व्यवस्थां हरिपुङ्गवेश्वरः विधाय वेश्म प्रविवेश वीर्यवान् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 29 सर्गः।